नमः कालप्रणयिताय कृष्णाय च नमः नमः निरसन्देहाय दृष्टायिताय च नमः विशालमित्राय पुष्काय नमते नमः नमः पुष्कराय पुष्टोरवित्रे चवे पुनः नमो वीर्याय नाविष्याय नोकाविष्टाय ते नमः नमः नीलाञ्जनाय छायानन्दनाय च नमस्ते सूर्यपुत्राय संसरिश्राय नमः नमस्ते सर्वभक्षाय बलयुक्ताय ते नमः सूर्यपुत्राय नमस्ते भास्करादित्याय च अग्रेय नमस्ते चक्रेशाय च नमो नमः नमो जन्मन्नगते च नमः रुद्राय नमस्ते तपसां दग्धं देहान्तं च नित्यं गोचराय च नमो नित्यं विदारित्यं अमृताय च नमः नमः एते च तस्यैते नमो नमः तस्यैतारिता राज्यं विष्णुस्तोरपिता दर्शनं देवनस्य च नमस्त्यं संसरिष्याय नमो नमः प्रसादं कुरु तेजतेजं माहोरात्रं प्रजा मतं प्रस्तां च प्रसन्नाय सर्वेश भाग्यकारिता